हरि ओम नमो नमः अचाटु चणकः विश्व संस्कृत सप्ताहार्या कुतिः विश्व संस्कृत सप्ताहार्या कुतिः इति विषयः। तत्र आदिपद्यं धन्य संस्कृत सप्ताह धन्य संस्कृत सप्ताह मासं वर्षं युगञ्च संस्कृतय मासं वर्षं युगञ्च संस्कृतय संस्कुरु भारत वर्षं संस्कुरु भारत वर्षं आर्षं विश्व उपास्व आर्षं विश्व उपास्व। अनन्तरं द्वितीयं पद्यं कृण्वन्तो विश्वमार्य कृण्वन्तो विश्वमार्य मार्याः पार्थाः पृथिव्यां प्रसरत मार्याः पार्थाः पृथिव्यां प्रसरत प्रचरत सप्तद्वीपान् प्रचरत सप्तद्वीपान् द्वीपी कुर्वन्तोह ब्रह्माण्डम् द्वीपी कुर्वन्तोह ब्रह्माण्डम्। अनन्तरं तृतीयं पद्यं संभाषध्वं पुत्राः संभाषध्वं पुत्राः राष्ट्रमातुः सनत्नीं तां वाचं राष्ट्रमातुः सनत्नीं तां वाचं दैवीं देवात्मानः दैवीं देवात्मानः प्रतिजागृतकल्ये साकल्येन प्रतिजागृतकल्ये साकल्येन। अनन्तरं चतुर्थं पद्यं भद्रैषा लक्ष्मीः सा भद्रैषा लक्ष्मीः सा वाचि भृतऋषिकण्ठो विकुण्ठः वाचि भृतऋषिकण्ठो विकुण्ठः सखायः सख्यानि भोः सखायः सख्यानि भोः प्रत्यभिजानीत कुटुम्बं विश्वं प्रत्यभिजानीत कुटुम्बं विश्वं। पञ्चमं पद्यं पश्यत पूर्णं निखिलं पश्यत पूर्णं निखिलं पूरयत पूरयत दिङ्महिमानं पूरयत पूरयत दिङ्महिमानं महाकालस्य कांक्षां महाकालस्य कांक्षां सार्थयत सरस्वती प्रवहतात् सार्थयत सरस्वती प्रवहतात्। धन्यवादाः नमो नमः।